श्रीमद् वाल्मीकि रामायणं सुंदरकांडं अष्टमः सर्गः पुनः पुष्पक विमानं विस्तरतो वर्णयति। सतस्य मध्ये भवनस्य संस्थितो महद्विमानं मणिरत्नचित्रितं प्रतप्त जाम्बूनदजालकृत्रिमं ददर्श धीमान् पवनात्मजः कपिः तदप्रमेय प्रतिकार कृत्रिमं कृतं स्वयं साद्विति विश्वकर्मणा दिवं गते वायुपते प्रतिष्ठितं व्यराजतादित्यपतस्य लक्ष्मतत् न तत्र किञ्चिन्न कृतं प्रयत्नतो न तत्र किञ्चिन्न बहार्धरत्नवत् न ते विशेषा नियता सुरेष्वपि न तत्र किञ्चिन्न महाविशेषवत् तपः समाधान पराक्रमार्जितम् मनस्समाधान विचारचारिणम् अनेक संस्थान विशेष निर्मितम् ततस्ततस्तुल्य विशेष निर्मितम् मनस्समादाय तु शीघ्रगामिनम् दुरासदं मारुततुल्यगामिनम् महात्मनां पुण्यकृतां महर्दिनां यशस्विनां अद्यमनु मुदा विवालयम् विशेषमालम्ब्य विशेष संस्थितं विचित्रकूटं बहुकूटमण्डितं मनोभिरामं शरदिन्दु निर्मलं विचित्रकूटं शिखरं गिरेर्यथा वहन्ति यत्कुण्डलशोभिताननः महाशना व्योमचरा निशाचराः विवृत्तविध्वस्तविशालोचना महाजवाभूतगणा सहस्रशः वसन्तपुष्पोत्करचारुदर्शनम् वसन्तमासादपि चारुदर्शनम् सपुष्पकं तत्र विमानमुत्तमम् ददर्श तद्वानरवीरसत्तमः। इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे अष्टमः सर्गः।